लक्षदीप कार्यक्रम से कृते अत्र मिनी लघु शबरीमलायां अत्र सज्जीकरणम् अभवत् अष्टाधिक एक लक्षं दीपाः दीपानां सज्जीकरणम् अत्र कृतवन्तः सर्वत्र अत्र दीपाः एव दृश्यन्ते सोपान मार्गे अभी मार्ग मध्ये पश्यतु दीपाः एव अत्र सर्वेषु स्थानेषु पूर्णं सोपान मार्गं अष्ट अधिक शतं सोपानानि संति तत्रापि दीपानां सज्जीकरणं कृतवन्तः सार्ध पञ्चवादने सायंकाले कार्यक्रमस्य आरंभं भविष्यति तस्मिन् समये दीप प्रज्वालनं कुर्वन्ति एतस्य मन्दिरं वनमध्ये अस्ति काननमध्ये अस्ति अतः बहु सुन्दरमेव शबरीमला यथा अस्ति तथा मुंबई महानगर्यां एतस्य मन्दिरम् अस्ति बहु पुरातन मन्दिरमेव षड्चत्वारिंशत्यधिक नवदशशततमे वर्षे अत्र अय्यप्पा पूजायाः आरंभम् अभवत् इति लिखितमस्ति किन्तु नेवल सिविल हाउसिंग कॉलोनी तेषां भवन समूहे एव एतस्य मन्दिरस्य मुख्यद्वारम् अतः भिन्न मार्गः नास्ति नेवल सिविल कॉलोनी अन्तः गत्वा एव अस्माकं एतस्य मन्दिरस्य मुख्यद्वारमस्ति बहु सुंदर मंदिरमेव पश्यतु वनमध्यमेव रात्रौ काले व्याघ्राः अभी अत्र आगच्छन्ति संजय गांधी वन उद्यानम संजय गांधी नेशनल पार्क पार्श्वे एव मंदिरस्य पुंगावनम् इति अतः शबरीमला यथा अस्ति तथा एव एतस्य मन्दिरमपि इदानीं सज्जीकरणं पूर्णं न अभवत् एतेषु स्थानेषु अपि दीपाः स्थापनीयं किन्तु अधः पश्यतु दीपाः इदानीं स्थापनं कृतवन्तः अनन्तरम् इदानीं तैलस्य तैलं स्थापयति अनन्तरं प्रज्वालनं सायंकाले एव मन्दिरस्य मुख्यद्वारम् एतदेव नेवल सिविल कॉलोनि कञ्जूर् मार्ग पश्चिमस्थाने अस्ति तत्रैव एतस्य मन्दिरस्य मुख्यद्वारम् मन्दिरस्य मुख्यद्वारं पश्यतु मिनी शबरीमला इति लिखितं तत्र मिनी शबरीमलायाः मिनी शबरीमला लक्षदीपसमर्पणम् अद्य दिनाङ्कमेव अत्र